अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। देशे सोत्साहं समाचरितं गतः। तत्र 79तमः स्वतन्त्रता दिवस समारोहः। प्रधानमन्त्री नरेन्द्र मोदी अनुक्रमं 12 वारं त्रिवर्णध्वजम् उत्तोलितवान्। विकसित शक्त आत्मनिर्भराधुनिक भारतस्य प्रारूपं च प्रकाशितवान्। तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः समरस्मारके वीरताङ्गतेभ्यः भटेभ्यः समर्पितवती श्रद्धाञ्जलिम्। राज्येषु अपि सविशेषम् अवलोकितं गतः स्वतन्त्रता दिवस समारोहस्य उत्साहः। दिल्ल्याम् अनेके केन्द्रीयमन्त्रिणः अथ लोकसभाध्यक्षाः त्रिवर्णध्वजम् उत्तोलितवन्तः। तावत् भारतीय जनता पार्टी इत्येतस्य दलस्य राष्ट्रीयाध्यक्षः जेपी नड्डा दलस्य मुख्यालये कृतवान् ध्वजारोहणम्। विदेशेषु अपि आचरितं गतः स्वतन्त्रता दिवस समारोहः। जगतः नेतारः प्रदत्तवन्तः शुभकामनाः। ट्रम्प पुतिन इत्येतयोः मध्ये अलास्का इत्यत्र समाचरितं त्रिहोरात्मकं शिखरोपवेशनम्। पुनरपि यूक्रेन संघर्ष विराम विषये नैव सञ्जाता सहमतिः। ट्रम्प इत्येषः कथितवान् प्रकरणे नाटो संघटनेन अथ ज़ेलेन्स्की इत्येतेन समं करिष्यति चर्चाम्। तावत् मॉस्को नगरे समाचरिष्यते अग्रिमम् उपवेशनम्। सम्पूर्णे अपि देशे सोत्साहं सश्रद्धं च समाचर्यमाणः श्रीकृष्ण जन्माष्टमी इत्येषः उत्सवः। मथुरा वृन्दावने लक्षशः श्रद्धालवः श्रीकृष्णस्य आराधनाय एकत्रिताः। ऑपरेशन सिन्दूर इत्येतत् समाश्रित्य अलङ्कृतं श्रीकृष्ण जन्मभूमि मन्दिरम्। क्रीडावार्तायां भारतस्य एम प्रणेशः चेन्नई ग्रैंड मास्टर्स शतरंज इत्येतस्याः प्रतियोगितायाः चैलेंजर इत्येतत् पुरस्कारं जितवान्। जर्मनी इत्येतस्य विन्सेंट कीमर इत्यसौ जितवान् प्रतियोगितायाः मास्टर्स इत्येतत् पुरस्कारम्। इदानीं वार्ताः विस्तरेण। देशस्य 79तमे स्वतन्त्रता दिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी ऐतिहासिके रक्तदुर्गे ध्वजम् उत्तोलितवान्। अथ देशम् अनुक्रमं 12 वारं सम्बोधितवान्। प्रायः 3अधिकैकशत निमेषात्मके स्वीये भाषणे प्रधानमन्त्री नरेन्द्र मोदी अनेकेषु प्रकरणेषु निजविचारान् प्रकाशितवान्। अथ देशस्य प्रत्येकमपि क्षेत्रम् आत्मनिर्भरं कर्तुं देशवासिनः विशेषतः युवानः असौ समाहूतवान्। आत्मनिर्भरता का नाता सिर्फ आयात और निर्यात, रुपये, पैसे, पाउंड, डॉलर यहां तक सीमित नहीं है। इतना सीमित अर्थ उसका नहीं है। आत्मनिर्भरता का नाता हमारे सामर्थ्य से जुड़ा हुआ। और जब आत्मनिर्भरता खत्म होने लगती है तो सामर्थ्य भी निरंतर क्षीण होता जाता है। और इसलिए हमारे सामर्थ्य को बचाए रखने, बनाए रखने और बढ़ाए रखने के लिए आत्मनिर्भर होना बहुत अनिवार्य है। स्वतन्त्रता दिवसावसरे प्रधानमन्त्रिणा प्रकाशितं भाषणं लाइफ लाइन इत्येतस्य चिकित्सालयस्य संस्थापकः डॉक्टर राजकुमारः प्रशंसितवान्। अथ उक्तवान् यत् स्वीये भाषणावधौ प्रधानमन्त्री नरेन्द्र मोदी रक्षा जीविकार्थिक क्षेत्रेषु प्रशासनेन कृतानि कार्याणि सविशेषं समुपवर्णितवान्। सेमीकंडक्टर इंडस्ट्री बढ़ाई के लिए जो करना सब कर दिया पिछले 4-5 साल। और अभी पहली बार इंडिया एक पूर्ण सेल्फ रिलायंट आत्मनिर्भर भारत सेमीकंडक्टर इंडस्ट्री में हम अभी आगे बढ़ने के लिए सब तैयार किया। जिनको रोजगार के बिना नौजवान हैं, इनके लिए एक स्टिमुलस पैकेज दिया 15,000 रुपये। ये सब के लिए एक शुरुआत है।
तत्रैव भारतं समेत्य विश्वस्य विभिन्नेषु क्षेत्रेषु 79तमस्य स्वतन्त्रतादिवसस्य भव्यं पर्व आयोजितं गतम्। परदेशेषु वर्तमानेषु भारतस्य उच्चायोगेषु दूतावासेषु च त्रिवर्णपताकासारेण स्वतन्त्रतादिवसः आयोजितः। एतस्मिन्नेव क्रमे यूएई इत्येतस्य दुबई इत्यत्र भारतस्य वाणिज्यदूतावासे बृहत् आयोजनं सम्पन्नम्। एतदतिरिच्य जपान, नेपाल, भूटान, बांग्लादेश, श्रीलंका, पाकिस्तान, मालदीव, वियतनाम देशान् समेत्य अन्येष्वपि देशेषु एवं विधाने भव्यानि आयोजनानि अभवन्, येषु भारतीय जनसमुदायेन स्वप्रतिभागिता कृता। स्वतन्त्रता दिवसम् आलक्ष्य दूरदर्शन भवने अपि त्रिवर्णध्वजप्रसारः अभवत्। प्रसारभारत्याः मुख्याध्यक्षः नवनीत कुमार सहगल इत्येषः राष्ट्रियध्वजं प्रसारितवान्। असौ लोकसेवा प्रसारकत्वेन आजनं समुचितसूचनाः सम्यक् समाचारान् च प्रसारित्वा 24/7/2000 यावत् समर्थितवान्। सामरिकरूपेण च सुदृढं भारतं विधातुं सहयोगाय उक्तवान्। आज देश 79वीं स्वतंत्रता दिवस मना रहा है। देश को बढ़ाने के लिए हम सब लोग जुटे हैं और लोक प्रसारक के नाते हमें न केवल जन जन को सही सूचनाएं, सही खबरें पहुंचानी है, बल्कि उनमें एक देश की भावना को विकसित भारत 2047 तक बनाने के लिए, हमारी विरासत को संजोने के लिए, समाज को एकजुट रखने के लिए ये सभी संदेश उन तक पहुँचाकर एक समर्थ आर्थिक रूप से और सामरिक रूप से समर्थ देश बनाने में सब नागरिकों को सहयोग देने की अपील करें। नागालैंड राज्यस्य राज्यपालपदासीनस्य 80-वर्षीयस्य एल गणेशन इत्येतस्य ह्यः निधनम् अभवत्। तेन ऑगस्ट मासस्य 8मदिनाङ्के चेन्नई स्थिते स्वावासे एव पतनात् शिरसि गभीरक्षतं प्राप्तं, येन तत्रत्ये एव अपोलो चिकित्सालये गहन चिकित्सानिरीक्षणे आसीत्। तत्रैव तस्य देहावसानमपि अभवत्। राज्यपालस्य गणेशन इत्येतस्य निधने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः शोकसंवेदनाः अभिव्यक्तवती। राष्ट्रपतिना सामाजिके सञ्चारपटले एक्स इत्यस्मिन् लिखितवती यत् नागालैंड राज्यस्य राज्यपालस्य ला गणेशन वर्यस्य निधनेन दुःखिता अस्मि। असौ राज्यसभायाः सदस्यः मणिपुर-पश्चिमबङ्गालयोः राज्यपालरूपेण कार्यं कृतवान्। स्वदीर्घसार्वजनिकजीवनकाले असौ जनानां कल्याणाय कार्यं कृतवान्। तमिलनाडुराज्यस्य देशस्य च विकासे तदीयं योगदानं स्मर्येत। अहं तस्य परिजनान्, प्रशंसकान् च प्रति स्वगभीरसंवेदनाः व्यक्तीकरोमि। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी अपि नागालैंड राज्यस्य राज्यपालस्य थिरुला गणेशन इत्येतस्य निधने शोकसंवेदनाः प्रकटितवान्। एतस्मिन् अवसरे सः एक्स इति सामाजिके सञ्चारपटले लिखितवान् यत् नागालैंड राज्यस्य राज्यपालस्य थिरु एल गणेशन वर्यस्य निधनेन दुःखम् अभवत्। असौ समर्पितराष्ट्रवादिरूपेण स्मर्येत, यः स्वकं जीवनं सेवायै राष्ट्रनिर्माणाय च समर्पयत्। सः तमिलनाडुराज्ये भाजपादलस्य विस्ताराय अतिशयेन श्रमं कृतवान्। तमिलसंस्कृतिं च प्रति तस्य स्नेहः अतिशयः आसीत्। मम संवेदनाः तस्य परिजनैः, प्रशंसकैः च सह सन्ति। ओम शान्तिः। साउथ कोरिया देशस्य विदेशमन्त्री चो ह्यून इत्येषः भारतयात्रायाम् अस्ति। राजधानीं दिल्लीं प्राप्तस्य चो ह्यून इत्येतस्य स्वागतं समाचरितम्। विदेशमन्त्रालयपक्षतः चो ह्यून इत्येतस्य आधिकारिकयात्रायाः सूचना प्रदत्तं गता। तावत् विदेशमन्त्रालयेन कथितं यत् साउथ कोरिया देशस्य विदेशमन्त्रिणः भारतयात्रावधौ द्वयोः देशयोः मध्ये चर्चा समाचरिष्यते। चो ह्यून इत्येतस्य एतया यात्रया उभयोः देशयोः सम्बन्धाः भूयोऽपि सुदृढाः भविष्यन्ति। जम्मूकश्मीरस्य कुपवाड़ा क्षेत्रे सुरक्षाबलैः 3 सन्दिग्धाः निगडिताः। भारतीयसेनया गोपनीयसूचनानाम् आधारेण जम्मूकश्मीरारक्षि CRPF इत्येतेन सह संयुक्ताभियानं कृत्वा कुपवाड़ा क्षेत्रस्य वझामा क्षेत्रे इमे 3 सन्दिग्धाः निगडिताः। तेभ्यः विस्फोटकास्त्राणि, भूशुण्डिकाश्च इत्यादिकम् अवाप्तम्। क्षेत्रे गवेषणाभियानं प्रवर्तते।
अद्य देशस्य भूतपूर्वप्रधानमन्त्रिणः अटल बिहारी वाजपेयी इत्येतस्य पुण्यतिथिः अस्ति। एतदवसरे दिल्लीस्थिते तदीयसमाधिस्थले सदैव अटल इत्यत्र विशेषप्रार्थनासभायाः आयोजनं विधीयेत। अनेन सहैव समस्ते अपि देशे तस्य स्मरणाय कार्यक्रमाः आयोज्येरन्। विदेशवार्तायां तावत् संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं रूस देशस्य च राष्ट्रपतिं व्लादिमीर पुतिन इत्येतं च अन्तरा अलास्का इत्यत्र प्रायः 3 होरात्मकम् उपवेशनं समाचरितम्। एतस्मिन् उपवेशने रूस यूक्रेन संघर्षविरामे पूर्णतः मतैक्यं नाभवत्। ट्रम्प इत्यसौ एतद् मेलनं यूक्रेन रूस युद्धं समाप्तीकरणदिशि महत्वाधायि पदक्षेपत्वेन उक्तवान्। उपवेशनस्य पश्चात् उभाभ्यां नेतृभ्यां स्वं स्वं वक्तव्यं प्रकाशितम्, किन्तु अवधेयमस्ति यत् तौ पत्रकाराणां प्रश्नान् न नीतवन्तौ। एतदवसरे पुतिन इत्यसौ अग्रिममेलनाय प्रस्तावम् उपस्थापितवान् यत् आगामि मेलनं मास्को नगरे भवेत् इति। अद्य सम्पूर्णे अपि देशे सोत्साहं सश्रद्धं च श्रीकृष्ण जन्माष्टमी महोत्सवः समाचर्यते। एतदर्थं मन्दिराणि भव्यतया मधुरीकृतानि सन्ति। एतदवसरे विशेषतः मथुरायां सुरक्षा संवर्धिता अस्ति। अत्र लक्षशः श्रद्धालवः कृष्णभक्ताः श्रीकृष्णस्य आराधनाय प्राप्नुवन्ति। मथुरास्थले ऑपरेशन सिन्दूर इत्येतत् समाश्रित्य श्रीकृष्ण जन्मभूमिमन्दिरम् अलङ्कृतम् अस्ति। क्रीडावार्तायां भारतस्य एम प्रणेशः चेन्नई ग्रैंड मास्टर शतरंज इत्येतस्याः प्रतियोगितायाः चैलेंजर इत्येतत् पुरस्कारं जितवान्। जर्मनी इत्येतस्य विन्सेंट कीमर इत्यसौ तावत् प्रतियोगितायाः मास्टर्स इत्येतं पुरस्कारं विजितवान्। प्रियाः वीक्षकाः, संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावली इति कार्यक्रमस्य प्रसारणं भवन्तः अद्य सायं 6:30 द्रष्टुं शक्नुवन्ति। एतस्य एव कार्यक्रमस्य पुनः प्रसारणं श्वः प्रातः 7:30 भविष्यति। पुरोहितः लोके जनस्य यथा जीवनं भवति तद्वत् भाषायाः अपि किमपि जीवनं भवति। तज्जीवनकाले वागेव कञ्चन पन्थानम् अन्विष्यति। शस्यश्यामलां मातरं वन्दे मातरम्। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।